बिंदुशः वदन्ति सूत्रं विना। अभी तो जसस स्थाने सी ओस आदेश पुनः फलितार्थ कः आगतः आसीत् विकल्पेन सर्वाशु विभक्तिषु अत्र अस्माभिः आत्तुं दृष्टमासीत् खलु प्रकारान्तरेण भवतु इत्युक्ते सूत्रान्तरेण तद् ज्ञापितं भवतु सः विषयः भिन्नः किन्तु तत्र अस्माभिः सर्वाशु विभक्तिषु आत्तविकल्पः दृष्टः आसीत् पुनः नकारान्तस्य शब्दस्य तत्रैव चर्चा परिसमाप्यते पुनः अद्य जकारान्तः शब्दः वर्तते एता आरभ्य पुनः जकारान्तानां शब्दानां चर्चा क्रियते पुनश्च अस्मिन् इत्युक्ते प्रकरणे यत् प्रकरणम् अस्माभिः इदानीम् आरप्स्यते तस्मिन् अस्माभिः वस्तुतः कृतसंज्ञायाः विषयः द्रक्ष्यते यद्यपि अस्माभिः अयं विषयः ज्ञायते कृतसंज्ञा कस्य अस्ति पुनः कृतसंज्ञायाः फलं भवति कृतद्धित समासाश्च इत्यनेन प्रातिपदिकत्वविधानम् तत्सर्वम् अत्र अस्मिन् प्रकरणे एते चर्चयिष्यन्ति अस्तु तर्हि ऋत्विज शब्दः चर्चनीयः अस्ति कः शब्दः अस्ति ऋत्विज शब्दः अस्ति ऋत्विज ऋत्विज शब्दः अस्ति अस्यैव प्रसङ्गः अस्ति पुनः अस्य प्रसङ्गे सूत्राणाम् उल्लेखः पुनः सूत्रेषु शब्दान्तरस्य परिज्ञानमपि अस्माकं जायते अस्तु वस्तुतः ऋत्विज शब्दस्य प्रकरणम् अस्ति तर्हि ऋत्विज शब्दः जकारान्तः अस्ति खलु जकारान्त पुल्लिङ्गशब्दः अस्ति ऋत्विज ज्ञायते खलु अस्माभिः ब्राह्मणः ऋत्विज समानार्थकः ऋत्विज शब्दः जकारान्त पुल्लिङ्गशब्दः अस्ति किन्तु अयं शब्दः कृदन्तः अस्ति इति वक्तव्यम् अस्ति आचार्याणां कृदन्तः शब्दः अस्ति अयं यतोहि एतस्य क्विन्नन्तत्वं निपातितम् अस्ति इत्युक्ते क्विन् प्रत्ययान्तः अयं शब्दः वर्तते इति निपातनं कृतम् अस्ति अस्तु सूत्रं चर्चयामः पुनः तत्रैव अस्माभिः विषयान् चर्चयिष्यते सूत्रमस्ति ऋत्विक् दध्रिक् श्रग् दिग् उष्णिक् अञ्चु युजि कृञ्चां च एतत् सूत्रमस्ति प्रकरणे इदानीं पश्यन्ति चेत् अस्यैव सूत्रस्य उल्लेखः ऋत्विज शब्दः कीदृशः वर्तते इति वक्तुम् अस्य सूत्रस्य उल्लेखः कृतः वर्तते यतोहि अस्मात् पुनः सुप्रत्ययः आनेतव्यः अस्ति चेत् अस्य प्रातिपदिकसंज्ञा अनिवार्या अस्ति अनिवार्या खलु अतः ऋत्विज शब्दः कीदृशः कः प्रत्ययः अस्ति अन्ते अथवा अर्थवत्वादेव प्रातिपदिकसंज्ञा विधेया तत्सर्वं संशयः समुत्पन्नः चेत् एतत् सूत्रम् उल्लिखन्ति सूत्रं किमस्ति ऋत्विग् दध्रिग् ऋत्विग् दध्रिक् श्रग् दिग् उष्णिक् उष्णिक् अग्रे किमस्ति वदन्ति उष्णिक् अञ्चु युजि युजि कुञ्चौ युजि कृञ्चां च सम्यक् कृञ्चां च एतत् सूत्रमस्ति अस्तु अत्र पुनः अंशान् विचारयामश्चेत् एतद् यद्यपि एकं पदं दृश्यते तथापि अत्र पदद्वयं विभक्तं विद्यते ऋत्विग् दध्रिक् श्रग् दिग् उष्णिग् एतत् पर्यन्तम् एकं पदम् अस्ति पुनः अस्ति अञ्चु युजि कृञ्चां पुनः चकारः अव्ययपदम् अस्ति सम्यक् किं किं पदम् अस्ति एकवारं वदन्ति वा ऋत्विज
ऋत्विक ददृक् ऋत्विक ददृक् ददृक् श्रग् दिग् उष्णिक् एतद् यत् पदमस्ति खलु एतत् प्रथमान्तं पदमस्ति सम्यक् प्रथम एकवचनान्तं पदमस्ति अत्र च समाहारद्वन्द्वसमासः विद्यते वयं जानीमः समाहारद्वन्द्वसमासे एकवचनं भवति खलु समाहारे एकवचनं भवति तत्र इत्युक्ते यावान् पदार्थः अस्ति तस्य वचनविवक्षा न क्रियते अतः एकवचनान्तम् एतत् पदमस्ति प्रथमान्तं च पदमस्ति सम्यक् अत्र कः कः अंशः विद्यते तत् पश्यन्तु ऋत्विक् अस्ति एकैकशः पदानि विचारयामः स्पष्टः भविष्यति ऋत्विक् पुनः दध्रिक् दध्रिक् पुनः श्रग् भगिनी भैमीटिकायां ददृश् एतद् यदा विच्छेदं कुर्मः यद्यपि वस्तुतः ददृश् शब्दः एव अस्ति किन्तु एतद् रूपं निर्मीय दत्तम् अस्ति प्रथमान्तानि रूपाणि सन्ति एतानि ऋत्विक् इति रूपं प्रथम एकवचने समास में तो प्रथमा एकवचन लेना ही पड़ेगा यतोहि तत्र तु अस्माभिः पदानि स्वीकर्तव्यानि खलु पुनः ऋत्विज शब्दः मूलशब्दः कः ऋत्विज शब्दः अस्ति तद् अस्माभिः द्रक्ष्यते कथम् अस्ति इति विग्रहवाक्ये एवं भवति ऋत्विग् अस्ति दध्रिक् अस्ति पुनः श्रक् अस्ति सम्यक् पुनः दिक् शब्दः अस्ति दिक् पुनः उष्णिक् उष्णिक् सम्यक् ऋत्विक् च दध्रिक् च श्रक् च दिक् च उष्णिक् च इति ऋत्विक् दध्रिक् श्रक् दिगुष्णिक् सम्यक् अस्तु एते शब्दाः अत्र सन्ति अयं यः अंशः अस्ति पुनः अयं निपातितांशः विद्यते इत्युक्ते अत्र ये ये शब्दाः सन्ति ते निर्मिताः वर्तन्ते ऋत्विक् इत्यत्र कः मूलशब्दः अस्ति ऋत्विज शब्दः अस्ति एतद् उष्णिक् अपि अत्रैव लिखामि पुनः लेखने सम्यक् भविष्यति उष्णिक् अत्र मूलशब्दः कः ऋत्विक् इत्यत्र मूलशब्दः अस्ति ऋत्विज् ऋत्विज् कः शब्दः अस्ति उच्चारयन्ति ऋत्विज् पुनः दध्रिक् इत्यत्र मूलशब्दः कः दध्रिश् सम्यक् पुनः श्रक् इत्यत्र मूलशब्दः कः श्रज् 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 पुनः दिक् इत्यत्र दिश् इति मूलशब्दः पुनः उष्णिक् इत्यत्र उष्णिः इति मूलशब्दः विद्यते उष्णिः सम्यक् अत्र यद्यपि सूत्रे बहूनां शब्दानाम् उल्लेखः कृतः अस्ति किन्तु अत्र यः यः शब्दः उल्लिखितः सः सर्वोऽपि शब्दः पुल्लिङ्गशब्दः नास्ति अत्र पुल्लिङ्गशब्दद्वयमस्ति केवलं ऋत्विजशब्दः पुल्लिङ्गे आं वदन्तु उष्णिः हकारान्तः अस्तु हकारान्त स्त्रीलिङ्गशब्दः अस्ति अयम् उष्णिः शब्दः पुनः दिश् शब्दः शकारान्त स्त्रीलिङ्गशब्दः विद्यते पुनः श्रज् शब्दः जकारान्त स्त्रीलिङ्गशब्दः विद्यते एतेषां त्रयाणां शब्दानां चर्चा अस्माभिः हलन्तस्त्रीलिङ्गप्रकरणे द्रक्ष्यते पुनः एतद् ऋत्विज शब्दः दधृश शब्दः च पुल्लिङ्गशब्दः विद्यते यस्य पुल्लिङ्गे प्रयोगः दृश्यते अत्रापि पुनः पश्यन्तु दधृश शब्दः कीदृशः अस्ति शकारान्त पुल्लिङ्गशब्दः विद्यते अतः प्रसङ्गानुगुणम् अस्ति यदा प्रत्याहारक्रमेण क्रमः आयास्यति तदानीम् अस्माभिः परिज्ञानं प्राप्स्यते
पुनः इदानीं जकारांत शब्दस्य चर्चा अस्ति चेत् ऋत्विज शब्दः तादृशः अत्र उल्लिखितः। सम्यक् अस्ति? अस्तु, अस्मिन् पदे प्रमुखः अंशः, एतत् स्पष्टं खलु? पुनः अत्र इदानीं पुनः एकं तु पदम् एतद् भवति उष्ण अञ्चु युजि क्रुञ्चाम्, एतत् पदं भवति। पुनः अत्र चकारः इति अव्ययपदं तु अस्ति एव, चिन्ता नास्ति। पुनः स्पृशोनुदके क्विन्, एतस्मात् सूत्रात् क्विन् प्रत्ययः आगच्छति, क्विन् इति पदम् आगच्छति, प्रत्ययबोधकं पदम्। सम्यक्, तदस्माभिः चर्चयिष्यते। पुनः एतानि यानि पदानि सन्ति, ऋत्विक् ऋत्विज् इति पदम् अस्ति, पुनः दध्रिश् इति शब्दः अस्ति, श्रज् इति शब्दः, दिश् इति शब्दः, उष्णिः इति शब्दः च, एते शब्दाः क्विन् प्रत्ययान्ताः निपात्यन्ते, अयम् अस्ति अर्थः एतस्य पदस्य, यतोहि क्विनः प्रसङ्गः अस्ति, क्विन् इति पदम् अस्मिन् सूत्रे अनुवर्तते। अतः अन्यः यः अंशः अस्ति, द्वितीयांशे भिन्नः अर्थः अस्ति तस्य, किन्तु अस्मिन् अंशे, एतत् प्रथमान्तम् अंश प्रथमान्तः अंशः अस्ति खलु अयम्, अस्य अर्थः भवति ऋत्विज शब्दः, दध्रिश शब्दः, श्रज शब्दः, दिश शब्दः, उष्णि शब्दः च क्विन् प्रत्ययान्तः निपात्यते। सम्यक्, इत्युक्ते एते शब्दाः क्विन् प्रत्ययान्ताः भवन्ति। अस्तु, सम्यक्। पुनः निपातनः एकः नूतनः शब्दः अस्माभिः इदानीं श्रूयते। निपातनं नाम किं, केनचित् ज्ञायते? लक्षणं विना एव निपतति, लक्षणं विना एव निपतति, प्रवर्तते लक्षशेषु अपि निपातनम्। सम्यक् अस्ति, लक्षणं विनैव इत्युक्ते पश्यन्तु, इदानीम् अस्माभिः यानि पदानि चर्च्यन्ते तत्र सूत्राणाम् आवश्यकता भवति, भवति खलु? सूत्राधारेण वयं रूपाणि साधयामः। यथा अष्टन् शब्दमेव पश्यन्ति चेत् तत्र सूत्रद्वयं दृष्टं, तदाधारेण रूपाणि साधितानि। सम्यक्, एवम् एव अस्माभिः सर्वेषां शब्दानां विषये सूत्राणि परिज्ञायन्ते, पुनः सूत्राधारेण तेषां सिद्धिः क्रियते। सूत्रेण यत् कार्यम् उच्यते तत् कार्यं शब्दस्य प्रक्रियायाम् अस्माभिः क्रियते। अस्तु, एतादृशमेव कुर्मः खलु वयम्? आम्, तत् उच्यते। पुनः सूत्राणि लक्षणानि अपि उच्यन्ते, इत्युक्ते सूत्रं लक्षणं, समानार्थकः शब्दः शास्त्रे प्रयुज्यते, सूत्रस्य कृते लक्षणशब्दः अपि अत्र शास्त्रे प्रयुक्तः विद्यते। सम्यक्, सूत्राणि लक्षणानि, तद्विहितं कार्यम् इत्युक्ते सूत्रेण कृतं यत् कार्यं भवति तत् किम् उच्यते? लाक्षणिकं कार्यम् उच्यते। किम् उच्यते? लाक्षणिकं कार्यम्, लाक्षणिकम् उच्यते, यतोहि सूत्र लक्षणं, समानार्थकः शब्दः अस्ति अस्मिन् शास्त्रे। पुनः लक्षणेन यत् कार्यं क्रियते तत् कार्यम् उच्यते लाक्षणिकं, लक्षणेन कृतं कार्यं लाक्षणिकम् इति। पुनः यस्य कार्यस्य विषये सूत्रं नास्ति, कानिचन कार्याणि अत्र शास्त्रे तादृशानि अपि सन्ति यानि जातानि किन्तु तेषां कृते सूत्राणि न सन्ति, तस्यां परिस्थितौ, इत्युक्ते यत् कार्यं जातम् अस्ति तस्यां परिस्थितौ तत् कार्यं कर्तुं किमपि लक्षणं नास्त्येव, तादृशं कार्यम् उच्यते निपातनम्। एतस्य कृते परिभाषा अस्माभिः वक्तुं शक्यते, लक्षणं विनैव निपतति प्रवर्तते लक्ष्येषु इति निपातनम्। सम्यक्, लक्षणं विनैव इत्युक्ते सूत्रं विनैव प्रवर्तते लक्ष्येषु इति निपातनम्। सम्यक्, इत्युक्ते तादृशं कार्यं वर्तते, आम् परिभाषां शृण्वन्तु एकवारं, लक्षणं विनैव, आम् लक्षणं विनैव निपतति, निपतति इत्यस्य कः अर्थः? प्रवर्तते इत्युक्ते तस्य प्रवृत्तिः भवति, लक्षणं विनैव निपतति प्रवर्तते, कुत्र प्रवर्तते? लक्ष्येषु, लक्ष्येषु प्रवर्तते, तादृशं किम् उच्यते? निपातनम् उच्यते। यत्र सूत्रं विनैव प्रयोगे
कार्यम अस्माभिः दृश्यते तत् कार्यम उच्यते निपातनम् अवगतम् अस्तु केनचित् अवगतम् केनचित् अवगतम् लाक्षणिकम् अवगतवन्तः हा इत्युक्ते यस्मिन् कार्ये सूत्रस्य सहकारः जातः विद्यते तत् कार्यमुच्यते लाक्षणिकम् पुनः सामान्यशब्देन अवगच्छन्तु यत् कार्यं जातम् अस्ति किन्तु तत्र सूत्राणि न सन्ति तत् कार्यं कर्तुं तादृशं कार्यं किमुच्यते निपातनम् इति सम्यक् सूत्रं विनैव यत् कार्यं जातम् अस्ति कार्यं तु जातं किन्तु तस्य कृते सूत्रप्रमाणं नास्ति तादृशं कार्यम् उच्यते निपातनम् इति सम्यक् आम् महोदय महोदय आम् वदन्तु किमिति एकवचनं वदन्ति वदामि वा आम् वदन्तु दया भगिनी वदतु लाक्षणिकं यद् लिखितं वर्तते अस्य परिभा लाक्षणिकं किम् इति तु भवती उक्तवती तर्हि अस्य उदाहरणं दातुं शक्यते वा तर्हि सम्यक्तया उदाहरणं यथा पश्यन्तु लाक्षणिकम् एतदस्ति अष्टौ शब्दः निर्मितः अस्माभिः अष्टौ शब्दे अष्टन् शब्दः अस्ति पुनः जस् प्रत्ययः अस्ति सम्यक् पुनः अष्टाभ्य औष इति सूत्रेण अत्र आत्वं कृतं पुनः औष आदेशः अपि विहितः सम्यक् कृतः खलु तर्हि एतत् कार्यद्वयम् अस्ति लाक्षणिकम् अर्थात् सूत्रेण जातम् अस्ति सम्यक् स्पष्टमस्ति पुनः निपातनम् इदानीम् अस्माभिः द्रक्ष्यते ऋत्विज शब्दः अस्ति सम्यक् अस्ति ऋत्विज शब्दः अस्ति अस्मात् निपातनम जो शायद मैंने एमए करते निघंटू पढ़ा था उसमें वही निपातन का है निघंटू में क्या लिखा है निपातन के विषय में नहीं मुझे इतना ही याद है कि निघंटू के बारे में कुछ पढ़ा था उसमें निपातन ही निपातन शब्द से विषय तत्र चर्चितम आसीत उच्चवचसु पदार्थस्य निपतन्ति निपात हां निपात शब्दः भिन्नः अस्ति खलु निपात संज्ञा भवति अस्माभिः ज्ञायते निपात एका जनाङ्ग निपात संज्ञा अपि अस्ति किन्तु सा संज्ञा भिन्ना पुनः निपातनं टर्मिनोलॉजी वर्तते शास्त्रीयम् इत्युक्ते शास्त्रीयं डेफिनेशन वर्तते इत्युक्ते पारिभाषिकः शब्दः विद्यते तद् वक्तुं शक्नुमः निपातन को ही अव्यय भी बोलते हैं क्या सामान्य भाषा में नहीं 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 निपात अव्यय ये फिर भिन्न चीजें हैं पर निपातन जो है ना निपातन ये शब्द भिन्न है अलग अर्थ में प्रयुक्त हो रहा है निपात संज्ञा भी है एक शास्त्र में उसमें संशय नहीं होना चाहिए हमारा है ना वो निपात संज्ञा भिन्न चीज है ना वो भिन्न भिन्न विषय है वो लेकिन यहाँ जो निपातन कह रहे हैं ना ये कह रहे हैं कार्य को सीधा सीधा देखें तो लाक्षणिक भी कोई कार्य है और निपातन जो है वो भी कोई कार्य है दोनों ही कार्य है ये समानता है दोनों की लेकिन दोनों में भेद क्या है एक में सूत्र प्रमाण से हम कार्य करते हैं जिसको लाक्षणिक कहा हमने और जिसमें हमारे पास सूत्र नहीं है कार्य करने के लिए फिर भी वो कार्य हो जाते हैं किसी आचार्य के प्रमाण से हमने उस कार्य को मान लिया है मतलब जैसे अगर सूत्रकार ने ना ऋत्विज शब्द बना के रख दिया है और सूत्रकार ये कह रहे हैं कि ये क्विबंत क्विनंत निपातित किए जा रहे हैं अर्थात इनसे क्विन प्रत्यय हो चुका है फिर हमको कुछ करने की आवश्यकता नहीं है हमको ये भी नहीं सोचना कि बीच में क्या प्रक्रिया हुई है उसमें कौन से सूत्र लगे हैं जो कार्य हुए हैं वो सब हो गए हैं बस सूत्र प्रमाण के बिना भी हो गए हैं कहीं सूत्र प्रमाण मिल भी सकता है और कुछ कार्यों के लिए सूत्र प्रमाण नहीं भी होगा लेकिन वो कार्य हुए हैं इस प्रमाण से हुए हैं आचार्य ने प्रयोग कर दिया है इसलिए वो निपातित कर दिए गए हैं कि सूत्र नहीं भी है फिर भी आप मान लीजिए कि यहाँ पे ऐसा हो गया है उसके लिए कोई सूत्र नहीं है हमारे पास ये कहा जाता है निपातन अस्तु
इदानीं आं वदन्तु सरोजी. लक्षणं विनैव निपतति लक्ष्येषु प्रवर्तते तत् निपातनम्. निपातनम् एवं वक्तुं शक्नुमः इत्युक्ते सूत्रं विनैव निपतति इत्युक्ते लक्ष्येषु दृश्यते यत् कार्यं तत् निपातनम् उच्यते. सम्यक् अग्रे चलामः इदानीं. किं सरोजी भवत्याः ध्वनि स्पष्टतया न श्रूयते. किं प्रष्टव्यमस्ति पुनः पृच्छन्तु. पुनरेकवारं वदतु. एतत् मार्जयामि अथवा एते शब्दाः दृष्टाः खलु एतत् मार्जयितुं शक्नुवन्ति. अहम् एतत् लाक्षणिकं पुनः निपातनम् एतस्य परिभाषां लिखामि लेखितुं शक्नुवन्ति. अस्तु लाक्षणिकम् इत्यस्य लिख्यते पुनः लाक्षणिकम् यतोहि अनेन लक्षणम् अस्माभिः ज्ञायते पुनः लक्षणं विनैव इति वक्तव्यं चेत् लाक्षणिकं किम् अस्ति इति ज्ञेयम्. अस्तु लक्षणं किं भवति. सूत्रम् सूत्रम् अस्तु लक्षणं सूत्रम् सम्यक् तद् विहितं कार्यं लाक्षणिकम् लाक्षणिकम् अत्र लिखितमस्ति एतदितः स्वीकर्तुं शक्नुवन्ति तद् विहितं कार्यम् एतदुच्यते लाक्षणिकम्. पुनः निपातनं किमुच्यते निपातनम् लक्षणं विनैव एतस्य कृते किं वक्तुं शक्नुमः लक्षणं विनैव सूत्रं विनैव वक्तुं शक्नुमः निपतति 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 इत्यस्यैव अर्थः भवति प्रवर्तते. प्रवृत्तिशब्दः अस्माभिः ज्ञायते खलु प्रवर्तते लक्ष्येषु कुत्र प्रवर्तते लक्ष्येषु इति एतदुच्यते निपातनम्. सम्यक् लक्षणं सूत्रं तद्विहितं कार्यं लाक्षणिकं पुनः लक्षणं विनैव निपतति प्रवर्तते लक्ष्येषु इति निपातनम्. सम्यक् इदानीं स्पष्टता सूत्रे किम् उक्तमस्ति ऋत्विग् दध्रिक् श्रग् दिग् ऊष्णिक् एते शब्दाः सन्ति एते शब्दाः क्विन्नन्ताः निपातिताः इत्युक्ते एते क्विन् प्रत्ययान्ताः सन्ति एतद् अस्माभिः ज्ञेयम्. अत्र अस्माभिः किमपि कार्यं न करणीयम् अस्ति पुनः एतस्मात् क्विन् प्रत्ययः अपि न करणीयः विद्यते वस्तुतः. अस्तु क्विन्नन्तः शब्दः अस्ति पुनः अग्रे क्विन् प्रत्ययस्य कृतसंज्ञा अस्ति एतद् अस्माभिः ज्ञास्यते पुनः ऋत्विज् शब्दस्य कृत्पद्यक् समासाश्च इत्यनेन प्रातिपदिक संज्ञा भविष्यति. अस्तु सम्यगस्ति एतद् अवगतं खलु. इदानीं द्वितीयं पदं पश्यामः अन्यानि पदानि च पश्यामः. महोदय अत्र लक्ष्येषु इत्युक्ते किं शब्देषु इति अर्थः भवति वा किमिति लक्ष्येषु इति निपातनं लक्षणं विनैव निपतति प्रवर्तते लक्ष्येषु लक्ष्येषु किन्तु लक्ष्यम् अस्ति पुनः लक्षणम् अस्ति. लक्षणं नाम सूत्रं लक्ष्यं नाम प्रयोगः. अस्तु यः प्रयोगः क्रियते यः शब्दः अस्माभिः निष्पन्नः दृश्यते तद् भवति लक्ष्यम् इत्युक्ते सूत्रस्य यत् प्रवृत्तिः सूत्रं लक्षणं पुनः तस्य यत्र प्रवृत्तिः भवति तदुच्यते लक्ष्यम्. सम्यक् शास्त्रे. अस्तु अग्रे चलामः इदानीम् अत्र द्वितीयं पदं किं प्रथमस्य पदस्य कः अर्थः जातः वदन्ति एकवारम् एकवारं कश्चन वदेत् ऋत्विग् दद्रिक् श्रग् दिग् उष्णिग् एतस्य पदस्य कः अर्थः ऋत्विग्
हाँ क्विन प्रत्ययांता निपात्यन्ते तत् कथम आगतम अस्मिन् सूत्रे एव क्विन इति पदम आगच्छति सम्यक् कस्मात् सूत्रात् स्पृहो नुदके क्विन इदानीं तस्य अधिक स्पष्टता भविष्यति अग्रे किं पदम अस्ति उष्णिक एतत् अञ्चु अञ्चु युजि कृञ्चाम अञ्चु युजि कृञ्चाम अत्र का विभक्ति दृश्यते दृश्यते खलु यतो हि आम् प्रत्ययान्तः शब्दः अस्ति अस्तु पुनः अत्र पदम् आगच्छति क्विन् इति कस्मात् सूत्रात् स्पृशो नुदके क्विन् एतत् सूत्रमस्ति स्पृशो नुदके क्विन् सम्यक् इतः क्विन् इति पदं सम्बध्यते चकारकारणेनैव एतस्य सम्बन्धः भवति च इति पदम् अत्र अस्ति खलु एतस्मात् कारणात् एव अत्र क्विन् इति पदं सम्बध्यते पुनः अत्र यत् षष्ठ्यन्तं पदम् अस्ति अत्र पञ्चम्यर्थे षष्ठी विभक्तिः विद्यते इत्युक्ते पदं यद्यपि षष्ठ्यन्तम् अस्ति तथापि तस्य अर्थः पञ्चम्यन्तसदृशः आगच्छति सम्यगस्ति अस्तु पुनः अञ्चु युजि कृञ्च एते त्रयः धातवः सन्ति के सन्ति एते धातवः सन्ति पूर्वं यत् पदं पठितं ते क्विन् प्रत्ययान्ताः शब्दाः आसन् पुनः एते धातवः सन्ति पुनः पञ्चम्यर्थे अत्र षष्ठी अस्ति अतः अस्य पदस्य कः अर्थः भविष्यति तस्य स्थाने धातोः इति वक्तुं शक्नुमः धातोः इति पञ्चम्यर्थ पञ्चम्यन्तः शब्दः अस्ति धातुशब्दः अयं पुनः धातुः अस्ति एतेभ्यः धातुभ्यः एतद् वक्तुं शक्नुमः एकैकशः वदामश्चेत् अञ्चु धातोः क्विन् प्रत्ययः भवति सम्यक् अञ्चु धातोः क्विन् प्रत्ययः भवति युजि धातोः क्विन् प्रत्ययः भवति पुनः कृञ्च धातोः क्विन् प्रत्ययः भवति अयमस्ति द्वितीयः अर्थः सूत्रे अंशद्वयम् अस्ति एकः निपातितांशः अस्ति द्वितीयः यत्र क्विन् प्रत्ययस्य विधानं कृतम् अस्ति प्रथमान्तं पदं यद् अस्ति तद् निपातितम् अस्ति ते क्विन् प्रत्ययान्ताः सन्ति इति निपातितं यतोहि क्विन् इति पदम् अत्र अस्ति पुनः एते क्विन् प्रत्ययान्ताः निपात्यन्ते अयमर्थः आगच्छति पुनः एते ये सन्ति धातवः एतेभ्यः क्विन् प्रत्ययः भवति इति द्वितीयांशः अस्ति अस्यैव च उल्लेखः अत्र अर्थलेखनक्रमे कृतः अस्ति ग्रन्थे प्रथमस्य अंशस्य वृत्तौ मूले उल्लेखः नास्ति सम्यक् तर्हि किं लिखितम् एभ्यः क्विन् स्यात् एभ्यः क्विन् स्यात् एतदेव लिखितं खलु एभ्यः क्विन् स्यात् इत्युक्ते अत्र एतेभ्यः धातुभ्यः क्विन् स्यात् यतोहि प्रथमं यत् पदमस्ति तत्तु प्रथमान्तम् अस्ति ते क्विन् प्रत्ययाः निपात्यन् क्विन् प्रत्ययान्ताः निपात्यन्ते पुनः अग्रे लिखन्ति अग्रे एतेषां धातूनां विषये अंशत्रयं वदन्ति मूले एव कस्यां परिस्थितौ क्विन् प्रत्ययः भवति तत्र किञ्चन विशेषकार्यम् अस्ति चेत् तस्य उल्लेखः कृतः विद्यते तद् अस्माभिः ज्ञेयम् अग्रे किं लिखन्ति अञ्चेः सुप्युपपदे इत्युक्ते अञ्चु धातोः क्विन् प्रत्ययः भवति इति तु सूत्रेणैव उक्तम् किन्तु सुपि उपपदे अनेन क्विन् प्रत्ययः भवति इति अभिप्रायः अस्ति अञ्चेः सुप्युपपदे एतल्लिखितं खलु इत्युक्ते सुबन्त उपपदं यदा भवति सुबन्तः शब्दः यदि उपपदे अस्ति पदस्य समीपे अस्ति तदानीम् एव अञ्चु धातोः क्विन् प्रत्ययः भवति स्वतन्त्रतया अञ्चु क्विन् प्रत्ययान्तः न सम्प्राप्यते सम्यक्
स्पष्ट अस्ति अयम् अंशः एकः अंशः अयम् अस्ति अंचु धातोः विषये। पुनः किं लिखन्ति युजि कृञ्चोः केवलयोः इत्युक्ते युजि धातोः केवलं युजि धातुः भवति उपपदं विनापि चेत् क्विण् प्रत्ययः भवति तथैव कृञ्च धातुः अपि उपपदं विनापि भवति चेदपि क्विण् प्रत्ययः भवति तस्मात् एतद् एव उच्यते युजि कृञ्चोः केवलयोः। अस्तु स्पष्टः आम् वदन्तु सुपि उपपदे नाम किम्। सुपि उपपदे इत्युक्ते सुबन्तः शब्दः उपपदम् इत्यस्य अर्थः भवति पदस्य समीपम् एतद् उच्यते तृतीयं पदमस्ति क्विन् इति सम्यक्। अत्र एकः अंशः उक्तः अञ्चुधातोः अञ्चुधातुः अस्ति खलु अस्मात् क्विन् प्रत्ययः भवतु एतत्तु सूत्रेण उक्तं किन्तु विशेषांशः कः उक्तः यदि अत्र सुबन्तः कश्चन शब्दः अस्ति उपपदे इत्युक्ते अञ्चु एतस्य समीपे सुबन्तं पदं भवतु चेदेव क्विन् प्रत्ययः भविष्यति। अस्तु अस्तु सम्यक् अस्तु। पुनः युजि कृञ्चोः केवलयोः एतदुक्तं खलु अर्थात् युजिद् योगे इति धातुः यः अस्ति युजि तस्मात् क्विन् प्रत्ययः भविष्यति अयम् अभिप्रायः। केवलयोः इत्युक्ते उपपदम् अत्र न अपेक्षितम् किमपि पदम् अत्र पदस्य समीपे नापेक्षितमस्ति सम्यक्। तथैव कृञ्च इत्यस्य विषयेपि उक्तमस्ति तृतीयः अंशः अस्ति कृञ्च कृञ्च धातोः अपि क्विन् प्रत्ययः भवति सम्यक् अयम् अंशः अस्ति एतत् अंशत्रयम् इदानीं यावत् उक्तमस्ति। अस्तु एतत् स्पष्टमस्ति धातोः किं प्रत्ययः तदैव भवति यदा तस्य समीपे किमपि शब्दः भवति इत्युक्ते सुबन्तः आम् सुबन्तम् अपेक्षितम् अस्ति उपपदे पदस्य समीपे। अस्तु पुनः अग्रे किं लिखन्ति कृञ्चेर् नलोपाभावश्च निपात्यते कृञ्चेः नलोपाभावश्च निपात्यते इत्युक्ते कृञ्च धातुः अस्ति पुनः क्विन् प्रत्ययः यदा भवति तदानीम् अत्र नकारस्य लोपः प्राप्तः अस्ति तत्र एकं सूत्रमस्ति अनिदितां हल उपधायाः किम् इति कितिङिति प्रत्यये परे अनेन उपधा नकारस्य उपधाभूतस्य नकारस्य लोपः क्रियते। अस्तु उपधाभूतस्य नकारस्य लोपः क्रियते लोपः प्राप्तः अस्ति न लोपः अत्र प्राप्तः यतोहि ककारः कित् इत्युक्ते क्विन् प्रत्ययः कित् प्रत्ययः अस्ति अस्ति खलु अतः अनिदितां हल उपधायाः किम् इति पुनः कृञ्च इत्यत्रापि चकारः हलन्तः अवशिष्टः भवति अत्र यः अकारः स अनुनासिकः स्यात्। अस्तु पुनः अत्र उपधा नकारस्य लोपः प्राप्तः अस्ति अनिदितां हलोपधायाः किम् इति अनेन यदा वयं क्विन् प्रत्ययं कुर्मः अस्मात् किन्तु अत्र नकारलोपः न भवति ञकारः अस्ति खलु ञकारः तु चकारकारणेन अस्ति पुनः चकारं पृथक् कुर्मः चेत् अयं वस्तुतः नकारः अस्ति खलु कृञ्च चकारस्य अस्ति अतः नकारस्य ञत्वं जातम् अस्ति। अस्तु अतः अत्र नकारलोपः प्राप्तः अस्ति अनिदितां हल उपधायाः किम् इति अनेन सूत्रेण किन्तु नकारलोपः न भवति यद्यपि तस्य निषेधाय किमपि सूत्रं नास्ति तथापि शास्त्रे अङ्गीक्रियते इत्युक्ते नकारलोपः न भवति अतः उक्तम् अस्ति कृञ्चेर् नलोपाभावश्च निपात्यते। निपात्यते इत्यस्य कः अर्थः सूत्रं विनैव नलोपाभावः सम्यक् वक्तुं शक्नुमः अतः एतद् अंशत्रयम् इत्युक्ते धातोः एतेभ्यः धातुभ्यः क्विन् प्रत्ययः भवति अयं सूत्रार्थः किन्तु त्रयाणां धातूनां विषये अंशानि उक्तानि सन्ति इत्युक्ते अञ्चुधातोः क्विन् प्रत्ययः तदा एव भवति यदा सुबन्त उपपदं भवति पुनः युजिधातोः कृञ्च धातोः च केवलयोः इत्युक्ते उपपदम् अपेक्षितं नास्ति तत्र स्वतन्त्रतयापि क्विन् प्रत्ययः भवितुम् अर्हति भवति। पुनः कृञ्च प्रत्ययस्य विषये अयम् अंशः उक्तः अस्ति यत्र अत्र
नकार लोपः प्राप्तः अस्ति किन्तु नलोपः भावः निपात्यते अस्तु एतद् अंशत्रयम् अस्ति प्रक्रियाक्रमे अस्माभिः अवधेयम् अस्तु यद्यपि एतेषाम् इदानीं प्रसङ्गः नास्ति युजि इत्यस्य अस्मिन् प्रकरणे उल्लेखः अस्ति अन्येषाम् उल्लेखः नास्ति किन्तु यदा कदापि क्रमः आयास्यति तदानीम् अयम् अस्माभिः विषयः स्मरणीयः सम्यक् अस्ति अस्तु एतस्य पुत्रस्य कनौ इतौ पुत्र क्विन् प्रत्यये ककारः नकारः च इतसंज्ञकः अस्ति एतत् लिखितम् अस्ति सम्यक् ककारः इतसंज्ञकः अस्ति पुनः आम् वदन्तु कृञ्च धातोः अर्थः किमिति धातोः धातुपाठे द्रष्टव्यं भविष्यति क्षणमेकं कृञ्च धातोः वदामि कृञ्च एतद् अस्ति कौटिल्याल्पि भावयोः कौटिल्यार्थे अस्ति पुनः अल्पी भावः कृञ्च धातोः अर्थः भवनं पुनः कौटिल्यः कौटिल्याल्पि भावयोः एतद् धातुपाठे लिखितम् अस्ति सम्यक् अस्तु पुनः एतस्य क्विन् प्रत्यये वयं स्वयमपि पश्यामश्चेत् अस्माभिः एवं तु सर्वोऽपि विषयः ज्ञायते अस्य विषये किन्तु स्पष्टतया सूत्राणाम् उल्लेखः इदानीं प्रकरणे अस्ति नकारस्य लोपः केन सूत्रेण भवति इति संज्ञा क्षन्तव्य एतसंज्ञा केन सूत्रेण भवति पुनः ककारस्य इतसंज्ञा केन सूत्रेण भवति पुनः इ इति अनुनासिकः अस्ति खलु अस्य इति संज्ञा केन सूत्रेण पुनः सर्वेषां लोपः भवति वकारः अवशिष्टः वकारस्यापि इति संज्ञा केन भवति साक्षात् लोपः एव क्रियते तत्र तस्य लोपः इत्यस्य आवश्यकता नास्ति इदानीम् अस्माभिः तस्य स्पष्टतया अर्थः ज्ञास्यते अस्तु पुनः एतस्य सूत्रस्य उल्लेखानन्तरं क्रिद तिङ् इति सूत्रम् उल्लिखन्ति इदानीम् एतदुक्तं खलु एतेभ्यः क्विन् प्रत्ययः भवति एते क्विन्नन्ताः निपात्यन्ते एतद् उक्तं खलु सूत्रेण इदानीं सर्वोऽपि शब्दः ऋत्विजशब्दः क्विन् प्रत्ययान्तः जातः अस्ति यतोहि निपातनं कृतम् अस्ति इत्युक्ते तेन क्विन् प्रत्ययः अस्ति क्विन्नन्तः सः शब्दः इति अस्माभिः ज्ञायते अस्तु पुनः क्विन्नन्तत्वात् तस्य प्रातिपदिकसंज्ञा करणीया अस्ति अतः कृतसंज्ञाम् उल्लिखन्ति सम्यक् अस्माभिः एतत् सूत्रं यद्यपि चर्चितम् अस्ति तथापि शब्दशः चर्चयामः क्विन् प्रत्ययस्य कृतसंज्ञा विधायकं सूत्रम् अस्ति क्रिद तिङ् किं सूत्रम् अस्ति सूत्रस्य सामान्यार्थः अस्माभिः खण्डद्वये वक्तव्यम् इत्युक्ते ऋत्विजशब्दः दधृशशब्दः श्रज्जशब्दः दिशशब्दः उष्णिः शब्दः च क्विन् प्रत्ययान्तः निपात्यते पुनः द्वितीयांशः अस्माभिः स्वीकरणीयः अञ्चुधातोः युजिधातोः कृञ्च धातोः च क्विन् प्रत्ययः भवति पुनः विशेषांशाः ये उक्ताः इत्युक्ते अञ्चुधातोः उपपदे सत्येव क्विन् प्रत्ययः पुनः कृञ्च धातोः नलोपा भावश्च निपात्यते एते अंशाः अस्माभिः ज्ञेयाः सम्यक् अस्तु अग्रे चलामः इदानीम् अस्य अर्थः स्पष्टः खलु पुनः क्विन् प्रत्ययस्य कृत् संज्ञा विधायकं सूत्रमस्ति किं सूत्रमस्ति क्रीडतिङ् सम्यक् कृत् अतिङ् इत्येवम् अस्य विग्रहः अस्माभिः कर्तुं शक्यते कः विग्रहः कर्तुं शक्यते कृत् पुनः अतिङ् कृत् अस्ति एकं पदं कृत् एतत् संज्ञाबोधकं पदमस्ति सम्यक् पुनः अतिङ् पदमस्ति अतिङ् इति सङ्घिखण्डे आगच्छति सम्यक् एतत् संज्ञासूत्रमस्ति कृदतिङ् इति संज्ञासूत्रमस्ति अनेन कृतसंज्ञा क्रियते सम्यक् का संज्ञा क्रियते
पुनः कृत अतिंग एतत् पदद्वयं सूत्रे अस्ति पुनः अत्र एकं सूत्रमस्ति तत्रोपपदं सप्तमीस्थम् अस्मात् सूत्रात् तत्र इति पदम् आगच्छति किं पदम् आगच्छति तत्र तत्र इति पदम् आगच्छति तत्र कुतः आगच्छति तत्रोपपदं सप्तमीस्थम् तत्रोपपदं सप्तमीस्थम् अस्य संख्या ज्ञायते तत्रोपपदं सप्तमीस्थम् एतस्य संख्या का तत्रोपपदं सप्तमीस्थम् 3192 साक्षात् पूर्वमस्ति एतदस्ति खलु एतस्य संख्या अस्ति तृतीयाध्यायस्य प्रथमपादस्य 92 इति सम्यक् पुनः तत्रोपपदं सप्तमीस्थम् सप्तमीस्थम् एतत् सूत्रम् इतः साक्षात् पूर्वमस्ति सप्तमीस्थम् क्षणमेकम् एतस्य 93 अस्ति आम् 93 अस्ति खलु एतस्य 93 अस्ति एतस्य अस्ति पुनः तृतीयाध्यायस्य प्रथमपादस्य 92 साक्षात् पूर्वमस्ति ततः तत्र इति पदम् आगच्छति पुनः इतः अपि पूर्वम् एकम् अधिकारसूत्रम् अस्ति अस्माभिः तस्य चर्चा कृता अस्ति प्रायः प्रकरणे धातोः इत्यधिकारस्य चर्चा कृता वा कदापि न कृता अस्तु इतः साक्षात् पूर्वम् एकम् अधिकारसूत्रम् अस्ति धातोः इति धातोः इति अधिकारस्य संख्या पश्यामश्चेत् धातोः धातोः इति अस्ति तृतीयाध्यायस्य प्रथमपादस्य 91 सूत्रम् अधिकारसूत्रमस्ति एतस्य अधिकारः पुनः तृतीयाध्यायस्य परिसमाप्तिं यावत् गच्छति अस्तु तत्र इति पदेन अस्य अधिकारस्य उल्लेखः अस्ति इत्युक्ते अस्मिन् धात्वधिकारे सप्तम्यन्तं पदम् अस्ति खलु तत्र इत्युक्ते धात्वधिकारे तत्र अस्य को अर्थः अस्ति तत्र इति पदस्य धात्वधिकारे अस्तु धात्वधिकारे पुनः धातोः इत्यस्य अधिकारे एतानि सूत्राणि अस्ति अतः अस्मिन् धात्वधिकारे धातोः इति अधिकारद्वयम् अस्ति अष्टाध्याय्याम् एकम् अस्ति धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इति यङ् प्रत्ययविधायकं यत् सूत्रमस्ति तस्मात् धातोः इति अधिकारः गच्छति उत्तरत्र पुनः एकम् अधिकारसूत्रमस्ति एतत् तृतीयाध्यायस्य प्रथमपादस्य 91 इति एतदपि धात्वधिकारः अयमपि धात्वधिकारः उच्यते पुनः तत्र इति पदेन धात्वधिकारे इति गृह्यते किन्तु कः धात्वधिकारः गृह्यते अयम् एव धात्वधिकारः गृह्यते नान्यः अस्तु अतः अस्मिन् धात्वधिकारे अर्थात् अथवा अत्र धात्वधिकारे अयम् अर्थः अस्माभिः सम्प्राप्यते तत्र पदस्य कः अर्थः प्राप्यते धात्वधिकारे इति सामान्य अर्थः जातः खलु किन्तु धात्वधिकारः कः भवतु यतोहि अधिकारद्वयम् अस्ति अष्टाध्याय्यां सर् इत्युक्ते उभयविध अधिकारे अस्ति वा अथवा अस्मिन् एव अस्ति एतत् स्पष्टतया उल्लिखन्ति अत्र धात्वधिकारे अथवा अस्मिन् धात्वधिकारे अस्तु पुनः अतिङ् अतिङ् इत्यत्र प्रथमान्तं पदमेव अस्ति वयं जानीमः किन्तु नयसमासः अस्ति खलु न तिङ् अतिङ् पुनः नयः अत्रापि पर्युदासार्थः अस्ति इत्युक्ते तिङ् भिन्नः तिङ् सदृशः सादृश्यं केन रूपेण गृह्यते प्रत्ययत्वेन गृह्यते अस्तु तिङ् भिन्नः तिङ् अपि प्रत्ययः अस्ति खलु पुनः तिङ् भिन्नः तिङ् सदृशः कः भविष्यति कश्चन प्रत्ययः भविष्यति अतः अस्मिन् धात्वधिकारे इति अर्थः कुतः तत्र इति पदाधारेण आगतः अस्तु अस्मिन् धात्वधिकारे अतिङ् अर्थात् तिङ् भिन्नः प्रत्ययः कृतसंज्ञकः भवति स्पष्टः अस्ति अस्य अर्थः तिङ् भिन्नः प्रत्ययः कृतसंज्ञकः भवति
अस्तु अस्मिन् धात्वधिकारे तिङ् भिन्नः प्रत्ययः कृतसंज्ञकः भवति। पुनः एतत् पश्यन्तु, अस्य सूत्रस्य संख्यां पश्यन्ति, ऋत्विक् दद्रिक् श्रग् द्विगुष्णि, एतद् यत् सूत्रम् अस्माभिः इदानीं चर्चितम् अस्ति तस्य संख्या अस्माभिः दृश्यते चेत् तृतीयाध्यायस्य द्वितीयपादस्य 56वां सूत्रम् अस्ति। पुनः अनेन कः प्रत्ययः क्रियते, क्विन् प्रत्ययः क्रियते, क्विन् प्रत्ययः पुनः धात्वधिकारे अस्ति, अस्ति यतोहि आरभ्य तृतीयाध्यायस्य समाप्तिं यावद् एतद् गच्छति, अतः अयं क्विन् प्रत्ययः अस्मिन् धात्वधिकारे अस्ति। पुनर्भिन्न अपि अस्ति, तिङ् तु नास्ति, अयं तिङ् भिन्नः अस्ति, अतः अस्य का संज्ञा भविष्यति, अस्मिन् धात्वधिकारे तिङ् भिन्नः प्रत्ययः कृतसंज्ञकः भवति, एतदेव उक्तम्, अतः क्विन् प्रत्ययस्य कृतसंज्ञा अस्ति। पुनः क्विन् प्रत्ययान्तः शब्दः किम् उच्यते, कृदन्तः उच्यते, उच्यते खलु, अस्तु, अतः क्विन् प्रत्ययान्तस्य शब्दस्य प्रातिपदिक संज्ञा केन सूत्रेण भविष्यति, कृत्तद्धितसमासाश्च, अयमेव अभिप्रायः अस्ति अत्र क्रीडतिङ् इति सूत्रस्य उल्लेखस्य। यद्यपि अस्माभिः प्रकारान्तरेण अयं विषयः मध्ये मध्ये चर्चितः अस्ति, तथापि सूत्रं न दृष्टम् आसीत्। अस्तु, अस्य अर्थं लिखन्तु। आं वदन्तु शुभा भगिनी। क्रीडतिङ् इत्यस्य सरलार्थम् एकवारं पुनः वदन्तु। अस्मिन् धात्वधिकारे, धातोः इति अधिकारः अस्ति खलु, अस्मिन् धात्वधिकारे तिङ् भिन्नः प्रत्ययः कृतसंज्ञकः भवति, सम्यक्, तदेव अत्र लिखितम् अस्ति। आम्, कृदतिङ् एतस्य वृत्तौ अपि एतदेव लिखितम् अस्ति। अत्र धात्वधिकारे, अत्र धात्वधिकारे इत्यर्थः कस्य पदस्य अस्ति, अत्र इति पदस्य, यतोहि सप्तम्यन्तं पदम् अस्ति, पुनः धातोः अधिकारः अस्ति, अतः सर्वनामशब्दः अपि अस्ति, एतस्मात् कारणात् धात्वधिकारे आगच्छति। पुनः स्पष्टतया लिखन्ति, अस्मिन् धात्वधिकारे अथवा अत्र धात्वधिकारे, अत्र वदामः, अस्मिन् वदामः, समानः अर्थः अस्ति खलु, द्वयमपि पदं सप्तम्यन्तम् अस्ति, अतः अत्र धात्वधिकारे अथवा अस्मिन् धात्वधिकारे। पुनः तिङ् भिन्नः प्रत्ययः, तिङ् भिन्नः प्रत्ययः इति अंशः कुतः आगतः, अतिङ्, न तिङ् अतिङ्, पुनः तिङ् भिन्नः पर्युदासः अस्ति, अतः प्रत्ययः अपि आगतः, सम्यक्, तिङ् भिन्नः तिङ् सदृशः प्रत्ययः। पुनः लिखन्ति कृतसंज्ञः स्यात्, कृतसंज्ञः स्यात्, कृत् इति संज्ञाखण्डः अस्ति, अतः कृतसंज्ञः स्यात्, अस्तु, सम्यगस्ति, अग्रे चलामः इदानीम्। इदानीं इतः परम् इत्युक्ते क्विन् प्रत्ययस्य कृतसंज्ञा अपि कृता, किन्तु तत्र वकारः अवशिष्टः आसीत्। यद्यपि अस्माभिः ज्ञायते वेरप्रिक्तस्य इति किञ्चन शास्त्रम् अस्ति, तस्यैव उल्लेखः अत्र क्रियते, यतोहि इदानीं यावत् वेरप्रिक्तस्य इति सूत्रं मूलकारेण नोल्लिखितम् अस्ति, अतः मूलकारदिशा अस्माभिः न ज्ञायते यत् वकारः अपृक्तसंज्ञकः, अपृक्तसंज्ञा उक्ता अस्ति, किन्तु अपृक्तस्य वकारस्य लोपविधायकं किञ्चन शास्त्रम् इदानीं यावत् मूले न दत्तम् अस्ति, तदेव अत्र उल्लिखन्ति वेरप्रिक्तस्य इति। अस्माभिः सर्वैरपि ज्ञायते, तथापि शब्दशः एतस्य अर्थं पश्यामः एकवारम्। अस्तु, क्रीडति इत्यस्य अर्थः स्पष्टः, अग्रे चलामः। पुनः वकारः, क्विन् प्रत्यये वयं जानीमः नकारस्य इति संज्ञा अस्ति, ई अनुनासिक अचवर्णस्य इति संज्ञा अस्ति, ककारस्य च इति संज्ञा अस्ति, पुनः तस्य लोपः इत्यनेन सर्वेषामपि लोपः, किन्तु वकारः अवशिष्टः भवति, तथापि तस्य लोपः केन क्रियते, एतद् एव इदानीम् उल्लिखन्ति वेरप्रिक्तस्य। किं सूत्रम् अस्ति वेरप्रिक्तस्य, सम्यक्, अत्र पदद्वयम् अस्ति, किं किं पदम् अस्ति, वेः इति एकं पदम् अस्ति,
पुनः द्वितीयं पदमस्ति अप्रिक्तस्य अप्रिक्तस्य अप्रिक्त संज्ञा अस्माभिः ज्ञायते खलु कस्य भवति एकाल रूपः इत्युक्ते एकवर्णात्मकः यः प्रत्ययः अस्ति तस्य अप्रिक्त संज्ञा अस्ति अस्तु सम्यक् पुनः अप्रिक्तस्य एतत् षष्ठ्यन्तम् अस्ति खलु पुनः वेः इत्यत्रापि एतद् वि इति पदस्य रूपम् अस्ति वि इत्यस्य रूपम् अस्ति पुनः अत्र इकारः उच्चारणार्थकः विद्यते क्वचित् अस्माभिः दृश्यते खलु अकारः उच्चारणार्थकः भवति अत्र इकारः उच्चारणार्थकः अस्ति अस्तु अतः वेः इति रूपम् अस्ति किन्तु अस्य अर्थः कः वकारस्य वक्तुं शक्नुमः यतोहि इकारः उच्चारणार्थकः अस्ति केवलम् अतः वेः इत्यस्य अर्थः भवति वकारस्य पुनः अप्रिक्तस्य अप्रिक्त इति संज्ञा अस्ति अतः एतद् वक्तुं शक्नुमः अप्रिक्त संज्ञकस्य वक्तुं शक्नुमः पुनः अत्र लोपो व्योर्वलि इति एकं सूत्रमस्ति ततः लोपः इति पदं सम्बध्यते किं पदं सम्बध्यते लोपः कुतः आगच्छति लोपो व्योर्वलि एतस्य संख्यां पश्यामश्चेत् षष्ठाध्यायस्य प्रथमपादस्य षट्षष्ठितमं सूत्रमस्ति एतत् इतः लोपः इति पदं सम्बध्यते लोपः अस्तु वेरप्रिक्तस्य इत्यस्य संख्या अस्ति अत्र तु उल्टा पुल्टा दत्तं भवति वेरप्रिक्तस्य अत्र प्रेमीटीकायां दत्तम् अस्ति वैमितिकाकारस्य किम् अस्ति स्त्रिया संख्या अस्ति एतस्य अस्ति सप्तषष्ठी इति नो चेत् इतः अनुवृत्ति कथं भवितुम् अर्हति एतस्य यदि पञ्चषष्ठी स्वीकुर्मः चेत् एतत्तु पूर्वशास्त्रं जातं खलु अनुवृत्ति एव न भवितुम् अर्हति अस्य संख्या वस्तुतः अस्ति एतत् वैमिकारस्य संख्या भिन्ना अहं बहुधा दृष्टवती अस्मि एभिः भिन्ना संख्या लिखिता अस्ति बहुत्र एतेषां संख्यामेलनं करणीयं चेत् एतेषां पुस्तके नैव करणीयं तत्रैव अस्माभिः पुनः लोपो व्योर्वलि इत्यस्य संख्या दृश्यते चेत् एतस्य पूर्वसंख्या दत्ता भविष्यति अतः वस्तुतः एतदस्ति षष्ठाध्यायस्य प्रथमपादस्य षट्षष्ठितमं सूत्रं पुनः इतः साक्षाद् अनन्तरं वेरप्रिक्तस्य इति अस्ति पुनः एतानि पदानि सन्ति इदानीं लोपः इति प्रथमान्तं पदम् अस्ति अतः विधेयांशः अस्ति एतद् अस्माभिः ज्ञायते अतः अप्रिक्तसंज्ञकस्य वकारस्य लोपः भवति एवं प्रकारेण अस्यार्थः आगच्छति सम्यक् अस्ति अप्रिक्तसंज्ञकस्य वकारस्य लोपः भवति इत्युक्ते प्रत्यये यदा केवलं वकारः अवशिष्टः भवति तदानीं तस्य लोपः भवति अस्तु क्विन् प्रत्यये वकारः अवशिष्टः आसीत् पुनः तस्य लोपः भवति वेरप्रिक्तस्य इति शास्त्रेण अतः क्विन् प्रत्ययस्यापि सर्वापहारी लोपः भवति क्विप् प्रत्ययवदेव सर्वापहारी लोपः क्विन् प्रत्ययस्यापि अस्ति एतद् अस्माभिः ज्ञातम् अस्तु इतः परं पुनः रूपाणि साधयिष्यन्ति ऋत्विजशब्दस्य पुनः आं वदन्तु अत्र वेरप्रिक्तस्य अत्र बि इति शब्दस्य षष्ठी एकवचनं वे तत्र इकार उच्चारणार्थम् अत्र यदि अकारः भवति तर्हि लाघव मात्रायाः लाघवं अधिकं भवति कथं यतोहि अकारान्तस्य पश्यन्तु इदानीं वेः अस्ति वस्य अस्ति आम् लघु कः अत्र लाघवः वे इत्यस्य अस्ति खलु एवं वः इति वक्तुं शक्नुवन्ति वकारस्य केवलं केवलं षष्ठ्यन्तम् अस्ति वकारे दशप्रत्ययः योजितः चेत् वः इति अस्ति किन्तु आचार्येण सूत्रं निर्मितम् अस्ति वेः अप्रिक्तस्य अतः तस्य सङ्गतिः अस्माभिः करणीयः वः अप्रिक्तस्य इत्येवं सूत्रं न लिखितम् अस्तु परन्तु किमपि प्रयोजनम् अस्ति वा किमिति
बी इकार उच्चारण उच्चारणाय किमपि प्रयोजनमस्ति वा नहीं तादृशं किमपि प्रयोजनं नास्ति न तादृशं प्रयोजनं नास्ति यतो हि अर्थः तु असौ एव आगच्छति वकारस्य इत्येव अस्तु उच्चारणार्थ अत्र तु लाघवं भविष्यति तर्हि किमर्थं वेर अप्रिक्तस्य इति उक्तं सूत्रे पुत्र सूत्रे वेर अप्रिक्तस्य वा और अप्रिक्तस्य इति उच्यते चेत् लाघवं भवति तद् विचारयितुं शक्नुमः किमर्थं नोक्तम् अस्ति किन्तु इदानीं यावत् एतस्य चर्चा मया न दृष्टा अस्ति क्वचिदपि आम् वदन्तु एते पृच्छन्ति वेः इत्यत्र इकारः उच्चारणार्थकः स्वीकृतः खलु अकारः स्वीक्रियता तत्र लाघवः अस्ति किन्तु अकारः उच्चारणार्थकः स्वीक्रियते चेत् तत्र लाघवः न भवति यतोहि वस्य इति रूपं भवति तत्र षष्ठ्यन्तं पुनः मया उक्तम् एतत् हलन्तेन वकारेण ङस् प्रत्ययः कर्तुं शक्यते लाघवार्थं तदेव पुनः पृच्छन्ति तथा किमर्थं न कृतम् अस्ति पुनः वे इति किमर्थं लिखितं वह इति किमर्थं न लिखितम् अस्तु एतत् पृच्छन्ति पुनः किमर्थं न कृतम् अस्ति इदानीं तु न ज्ञायते मया तद् अहं पृष्ट्वा सूचयितुं शक्नुवन्ति क्वचित् ज्ञायते कदाचित् चेत् अस्तु आं महोदय वह अप्रयुक्तस्य इति किमर्थं नोक्तम् एतत् न वक्तुं शक्यते इदानीम् अस्तु उच्चारणार्थकः क्वचित् स्वीक्रियते क्वचित् न स्वीक्रियते एतद् अस्माभिः शास्त्रे वैषम्यं दृश्यत एव क्वचित् उच्चारणरहितस्य वर्णस्य षष्ठ्यन्तं दत्तं भवति क्वचित् तत्रैव उच्चारणार्थकः अकारः योजितः पुनः तस्य रूपं साधितं वस्तुतः किमस्ति व्याख्याकारैः एतस्य सूत्रकारस्य सङ्गतिः सर्वत्रापि दर्शिता अस्ति यथा कथञ्चित् अपि पुनः तेन इष्टसिद्धिः यथा भवतु तथा व्याख्या कृता अस्ति एतदेव वयम् इदानीं तु एतदेव किमिति वि मे इकार उच्चारणार्थं है तदेव यतोहि वेः इति वदामश्चेत् वकारः अकारः च एतदागच्छति खलु किन्तु पुनः वैषम्यम् अस्ति वकारः इकारः सहैव अप्रयुक्तसंज्ञकः न भवितुम् अर्हति पुनः अप्रयुक्तसंज्ञकस्य एतस्य लोपः उच्यते अतः तस्य सङ्गतिः कृता अस्ति इकारः तत्र उच्चारणार्थकः अस्ति मुखसुखार्थम् इकारः अस्ति पुनः वस्तुतः अर्थः कः वकारः इत्येव अर्थः अस्ति पुनः व इति वक्तव्यं चेत् उच्चारणं वस्तुतः न सम्भवति एव अचवर्णं विना अतः उच्चारणं सहजभावेन भवतु एतदर्थं कश्चन अचवर्णः योजितः भवति इति वयं जानीमः अतः उच्चारणार्थकः वर्णः योजितः पुनः रूपं साधितम् अस्ति अस्तु ततः परं ऋत्विजशब्दः इदानीं क्विन् प्रत्ययान्तः अस्ति अस्माभिः ज्ञातः कृदतिङ् इत्यनेन क्विन् प्रत्ययस्य कृतसंज्ञा अस्ति अतः कृत्तद्धितसमासाश्च इत्यनेन ऋत्विजशब्दस्य प्रातिपदिकसंज्ञा भवति पुनः तस्मात् स्वादीनाम् उत्पत्तिः भवति सम्यक् सुप्रत्ययः आगच्छति पुनः सुप्रत्यये परे आम् वदन्तु ऋत्विग् दद्रुग् इति सूत्रेण वृत्तौ यत् लिखितमस्ति कनाबितौ इत्यस्य कनौ इतौ ककारः नकारः च इति संज्ञकः कनौ इतौ क च न च कनौ अत्रापि नकारे अकारः पुनः उच्चारणार्थकः अतः कनौ इति रूपं जातं खलु उच्चारणार्थकः न भवति चेदपि औप्रत्ययः अस्ति कनौ इति भवति सम्यक् कनौ ककारः नकारः च एतसंज्ञकः कनौ इतौ एतदस्ति पुनः औ अस्ति ई अस्ति एचो अयवायावः इत्यनेन आवादेशः कनावितौ सम्यक् अस्तु अग्रे चलामः इदानीं पुनः एकं सूत्रम् आयास्यति कुत्व विधायकं पुनः एतस्य रूपं साधितं भवति ऋत्विजशब्दस्य श्वः साधयामः अथवा अद्यैव कुर्मः श्वः कुर्मः अस्तु तर्हि एतत् किञ्चित्
पश्यन्तु क्विन् प्रत्ययस्य कुः इति अग्रिमं शास्त्रमस्ति, तद् अस्माभिः श्वः चर्चयिष्यते प्रसङ्गे। पुनः सर्वाणि रूपाणि, तत्र किमपि नास्ति। पुनः अग्रे केवलं कुत्वं भवति, क्वचित् क्वचित् पुनः प्रत्ययमेलनं भवति, क्वचित् साक्षात् प्रत्ययमेलनं भवति, एवं कृत्वा एतस्य रूपं निष्पद्यते। अस्तु, इतः परं पुनः युज शब्दात् क्विन् प्रत्यये कृते सति यद् रूपं निष्पद्यते तद् दत्तम् अस्ति। एतद्वयं वयं श्वः चर्चयामः। अस्तु, अत्रैव विरमामः। पुनः प्रश्नाः सन्ति चेत् पृच्छन्ति इतोपि। अस्तु तर्हि, सर्वेभ्यो नमस्कारः। अत्र क्विन् प्रत्ययस्य वकारः एव अवशिष्टः भवति, तत्तु उपदेश अवस्थायां हल इति न तस्मात् कारणात्।